अभिवादये। अहमस्मि ऋषिराजपाठकः। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। प्रशासनेन मुद्रापत्ररहितशुल्कव्यवहारं वर्धयितुम् IRCTC इत्यन्तर्जालमुखेन यात्रापत्रारक्षणविधौ सेवाशुल्कराहित्यम् उपपादितम्। सौविध्यमिदं दिसम्बरस्य 31तमं वासरं यावत् प्रवर्तते। विमुद्रीकरणस्य समस्याकुलेभ्यो जनेभ्यो व्यवहारसौविध्याय प्रशासनेन इदम् उद्घुष्टम्। नागरिकोड्डयनमन्त्रालयेनापि समेषु विमानपत्तनेषु वाहनसंस्थापनस्थलशुल्कसौविध्यं संवर्ध्य नवम्बरस्य 28 दिनं यावत् समुद्घुष्टम्। अनया शुल्कमुक्त्या यात्रिभ्यः सौविध्यं भविष्यति। संसदः सदनद्वये चतुर्थेभ्यः विमुद्रीकरणविषयात् कार्याचरणे बाधानुभूता। लोकसभा राज्यसभयोः उपवेशनानि भूरिव्यवधानानन्तरम् आदिनं स्थगितानि। स काङ्ग्रेसं विपक्षिदलानि नियमान् प्रधानमन्त्रिणं च सदने आह्वातुं याचनाकोलाहलं कुर्वते। किञ्च प्रशासनं वारं वारं ब्रूते यत् तद् विपक्षिदलैः साकं चर्चायै सन्नद्धम् अस्ति, परं विपक्षिदलानि जनताहितविषये चर्चयितुं नेच्छन्ति। जम्मूकाश्मीरे उपनियन्त्रणरेखं कुपवाडा जनपदस्य माछिल क्षेत्रे पाकिस्तानीयसेनया कृतभुशुण्डीगोलिकाप्रहारे भारतस्य युववीरसैनिकत्रयं वीरगतिम् आलिङ्गीत्। सूत्रैः संसूच्यते यत् पाकिस्तानेन पुनः भारतीययुववीरेण सह नृशंसव्यवहारः कृतः। अपरतः अन्यत्र जम्मूकाश्मीरे सुरक्षाबलैः आतङ्कित्रयं निहतम्। प्रधानमन्त्री नरेन्द्र मोदी भाजपा नेतारं केदारनाथ साहनीम् उररीकृत्य लिखितं पुस्तकं लोकायार्पयत्। प्रधानमन्त्रिणा केदारनाथ साहनीं प्रति श्रद्धाञ्जलिभरोभ्यर्पितः। अमुना सानीजीवनं वर्णयता भाजपादलविकासे तद् योगदानं स्मृतं। तेनोक्तं यन्मूल्यानां हननं जीवने चिन्तायाः बृहत्तमं पदं वर्तते। जनैः साहनी प्रस्तुतानि उदाहरणानि अनुसरणीयानि। वागीशशास्त्री नाम्ना प्रख्यातस्य संस्कृतभाषायाः अप्रतिमविपश्चितः प्रोफेसर भागीरथी प्रसाद त्रिपाठिनः जन्मनः 83तमाब्दपूर्त्यवसरे विगते रविवासरे वाराणस्यां वाग्योगसम्मानसमारोहः समायोज्यत। अस्मिन्नवसरे तिसृषु श्रेणीषु नैके विद्वांसः समभिनन्दिताः। सभाजितविद्वत्सु अन्यतमः अवर्तत ज्ञानपीठपारितोषिकेण सत्कृतः पद्मभूषणः महामहोपाध्यायः प्रोफेसर सत्यव्रतः शास्त्री। सम्प्रति द्रुतवार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना जनाः अध्यर्थिताः यत् ते विमुद्रीकरणम् अभिलक्ष्य स्वीयाः प्रतिक्रियाः दद्युः। सन्दर्भेऽस्मिन् प्रधानमन्त्री नरेन्द्र मोदी जनान् 10 प्रश्नान् अपृच्छत्। सममेव विमुद्रीकरणमुद्दिश्य प्रवर्तमाने सर्वेक्षणे प्रतिभागमपि ग्रहीतुं तेन निवेदितम्। लोकसभायाः 4 विधानसभायाश्च 8 स्थलानाम् उपनिर्वाचनेषु सम्मिश्रित परिणामाः परिलक्षिताः। संसदीय स्थलेषु असमे, मध्यप्रदेशे च भाजपादलं, पश्चिमबङ्गाले तृणमूल कांग्रेसदलं विजयश्रियम् अध्यगच्छत्। अरुणाचल विधानसभायां भाजपादलेन विजयो अधिगतः। गतदिने नवदिल्ल्यां भाजपा संसदीय दलोपवेशनं समायोजितम्। उपवेशनेऽस्मिन् विपक्षम् अभिलक्ष्य वाग्बाणैः प्रहारं कुर्वता वित्तमन्त्रिणा अरुण जेटलिना प्रतिपादितं यत् प्रशासनं विमुद्रीकरणम् आदाय चर्चार्थं सज्जं वर्तते। तेन इदमपि प्रतिपादितं यत् प्रशासनेन एकः उत्साहपूर्णपदन्यासो विहितः। नागर विकास मंत्रिणा वेंकैया नायडुना समुद्घुष्टं यत् नगरेषु निवसताम् आर्थिकदृष्ट्या निर्बलजनानां कृते प्रधानमन्त्री आवास योजनान्तर्गतं गृहनिर्माणस्य अनुमतिः प्रशासनेन प्रदत्ता। छत्तीसगढ़स्य सुकामा जनपदे नक्सलवादिभिः प्रसारितेन IED इति विस्फोटकेन CRPF इति बलस्य उपनिरीक्षकः BS बिष्टः हुतिं प्राप्तः। गम्भीररूपेण व्रणितो मुख्यारक्षी सुधाकर रावः प्राथमिकोपचारानन्तरं जगदलपुरस्थं चिकित्सालयं प्रापितः। उच्चतम न्यायालयेन दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य सा याचिका निरस्तीकृता, यस्यां सः याच्याम् अकरोत् यत् अरुण जेटली द्वारा प्रस्तुतां मानहानि याचिकाम् अभिलक्ष्य निम्न न्यायालयेन विधीयमाने वादश्रवणे विरोधः भवेत्। गतदिने भारतेन स्वदेशनिर्मितं परमाणु क्षमतान्वितम् अग्नि 1 इति नामकं प्रक्षेपास्त्रम् ओडिशायाः तटवर्ती क्षेत्रात् परीक्षितम्। अस्य प्रक्षेपास्त्रस्य परीक्षणं सेनाकृते समुष्ठितम्। अमेरिकायां प्रायेण 35 बालकान् आदाय गच्छतः एकस्य बसयानस्य वृक्षेण सह घट्टनं सञ्जातं, येन 5 बालकाः मृत्युम् उपगताः।
अमेरिकायाः नवनिर्वाचितेन राष्ट्रपतिना डोनाल्ड ट्रम्पेण स्वीयाः नीतिः योजनाश्च साकारीकर्तुम् आरम्भो विहितः। स्वीयपदभारनिभालनस्य प्रथमे दिवसे एव TPP इति विश्वस्य बृहत्तमसन्धितः अमेरिकां बहिः निष्कासयितुं सङ्कल्पः संस्मारितः। विराट कोहली स्वीय क्रीडाजीवने प्रथमवारं निकषमानाङ्के चतुर्थस्थानं प्राप्तः। विशाखापत्तन निकषे 67,181 च धावनाङ्कान् निर्माय अमुना पदम् एतद् अधिगतम्। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।